नमांसि मित्राणि संस्कृतनाम देवी वाक् इति श्रूयते खलु तत् सत्यम् एव यतोहि संस्कृतभाषा अस्माकं भारतीयसंस्कृतेः परिचायिका वर्तते। संस्कृतमेव संस्कृतिः इति वक्तुं शक्नुमः। साम्प्रतं सर्वत्र अस्य प्रचार प्रसार जायमानः वर्तते। सम्पूर्णेऽपि विश्वे संस्कृतदिवसस्य आयोजनं श्रावणमासस्य पूर्णिमायाम् आचर्यते। अस्मिन्नवसरे संस्कृतभारती सौराष्ट्रप्रान्तद्वारा प्रतिवर्षं संस्कृतदिवसः समायोज्यते, यस्मिन् विभिन्नाः स्पर्धाः, व्याख्यानभाषणश्लोकगानानि भवन्ति। जनाः आनन्देन भागं वहन्ति। अस्मिन् पर्यायेऽपि अचिरादेव आरप्स्यते। संस्कृतदिवसः आगच्छन्तु, सम्मिल्य संस्कृतभाषायाः प्रचारं कुर्मः। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वाम् अनुबध्नामि रक्षेमाचलमाचल।